ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टूयमानोऽप्यगुणो विभुर्व्ययते तरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लिङ्गानुशासनम् इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। अत्र वयं सर्वादौ सूत्रं पठितवन्तः शतादिः संख्या इति। तत्र शतादिः संख्या या वर्तते सा संख्या नपुंसकलिङ्गे भवति इति। शतं सहस्रम् इति उदाहरणद्वयं दृष्टं। ततः शतादिः इति किम्, एको द्वौ बहवः इति प्रत्युदाहरणं विचारितं। संख्येति किं, शतशृङ्गो नाम पर्वतः इति चापि प्रत्युदाहरणान्तरं दृष्टम्। ततः शतायुतप्रयुताः पुंसि च इति अग्रिमं सूत्रं पठितम्। शतादयः एते शब्दाः पुल्लिङ्गे अपि भवन्ति। अयं शतः इदं शतम् इत्यादि। ततः लक्षाकोटिः स्त्रियाम् इति अग्रिमं सूत्रं पठितम्। इयं लक्षा इयं कोटिः इति उदाहरणं दृष्टम्। उदाहरणद्वयं दृष्टं। वा लक्षानियुतं च तत् इति इत्यमरात् क्लीबेऽपि लक्षम् इत्युक्तं। ततः शङ्कुः पुंसि इति अग्रिमं सूत्रं पठितं। शङ्कुशब्दः पुल्लिङ्गे भवति इति तस्य अर्थः दृष्टः। सहस्रः क्वचित् इति अग्रिमं सूत्रं दृष्टम्। अयं सहस्रः इदं सहस्रम् इति। ततः मन् द्व्यच्को कर्तरि, मन् प्रत्ययान्तः द्व्यच्कः क्लीबः स्यान्न तु कर्तरि इति अग्रिमं सूत्रं पठितं। वर्म चर्म इति उदाहरणद्वयं तत्र दृष्टं। द्व्यच्कः किम्, अणिमा महिमा इति प्रत्युदाहरणं दृष्टम्। अकर्तरि किं, ददाति इति दामा इति च प्रत्युदाहरणान्तरम् अत्र दृष्टम्। ततः ब्रह्मन् पुंसि च इति अग्रिमं सूत्रं पठितम्। अयं ब्रह्म इदं ब्रह्म इति सूत्रस्य उदाहरणद्वयं पठितं। नामरोमणि नपुंसके इति अग्रिमं सूत्रं पठितं। नामन् इति शब्दः नपुंसकलिङ्गे भवति, रोमन् इति चापि शब्दः नपुंसकलिङ्गे भवति। मन् द्व्यच्कः इत्यस्य अयं प्रपञ्चः इत्युक्तम्। अहं स्मरन्नस्मि यत् गतपाठे मया इदं सूत्रं पठितं विस्मृतम्। अस्तु, अधुना वा स्मृत्वा पठितम्। ततः असन्तो द्व्यच्कः इति अग्रिमं सूत्रं पठितम्। असन्तशब्दः द्व्यच्कश्च यः सः नपुंसकलिङ्गे भवति, यशः मनः तपः इति। द्व्यच्कः किं, चन्द्रमाः, चन्द्रमस् इति शब्दः असन्तः परन्तु द्व्यच्को न, अतः पुल्लिङ्गे भवति। अप्सराः स्त्रियाम्, एताः अप्सरसः नाम अप्सर इति शब्दः, अप्सरस् इति शब्दः असन्तः स्त्रीलिङ्गे भवति। प्रायेण अयं बहुवचनान्तः इत्युक्तं। ततः त्रान्तः इति सूत्रं पठितं। त्रान्तं नपुंसकलिङ्गे भवति। पत्रं छत्रम्, अस्य अपवादः पठितः। यात्रा मात्रा भस्त्रा द्रष्ट्रा वृत्राः स्त्रियामेव, एते यात्रादयः शब्दाः स्त्रीलिङ्गे भवन्ति इति तस्य अर्थः दृष्टः। ततः भृत्रा मित्रछात्रपुत्रमन्त्रवृत्रमेढ्रोष्ट्राः पुंसि, एते भृत्रादयः शब्दाः पुल्लिङ्गे भवन्ति इति पठितं। ततः तत्र पत्रपात्रपवित्रसूत्रच्छत्राः पुंसि च इति अग्रिमं सूत्रं पठितं। पत्रादयः एते शब्दाः तत्र पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति। ततः बलकुसुमशुल्बपत्तनरणाभिधानानि इति अग्रिमं सूत्रं पठितम्। अत्र इमानि नपुंसकलिङ्गे भवन्ति सूत्रस्य अर्थः बलं कुसुमम् इत्यादीनि उदाहरणानि प्रकृतिप्रत्ययविभागपूर्वकतया चिन्तितानि। ततः पद्मकमलोत्पलानि पुंसि च इति अग्रिमं सूत्रं पठितं। पद्मादयः शब्दाः एते पुंसि अपि भवन्ति, अतः तत्र पद्मः पद्मम् इति उभयथा अपि भवति। पद्मादयः शब्दः कुसुमाभिधायित्वेपि द्विलिङ्गाः स्युः इति।
अमरोप्याः वा पुंसि पद्मनलिलम् इति एवं अर्धचन्द्रादिसूत्रे तु जलजे पद्मं नपुंसकमेव इति वृत्तिग्रन्थः मतान्तरेण नेयः इत्युक्तं। ततः आवह सङ्ग्रामौ पुंसि इति सूत्रं पठितम्। आवह सङ्ग्राम इति शब्दद्वयं पुल्लिङ्गे एव भवति। बलकुसुमशुल्बे इत्यादिना तत्र नपुंसकलिङ्गप्राप्तिः जाता, परन्तु प्रकृते पुल्लिङ्गता विधीयते। आजिः स्त्रियामेव इति अग्रिमं सूत्रं पठितम्। आजिशब्दः सङ्ग्रामवाचकः स्त्रीलिङ्गे एव भवति इति तत्र पठितम्। फलजातिवाचकः शब्दः नपुंसकलिङ्गे भवति इति सूत्रस्य अर्थः दृष्टः। आमलकम् आम्रं वृक्षजातिस्त्रियामेव क्वचिदेव इदम् इति तत्र हरीतकी इति सूत्रस्य इति उदाहरणम् अस्माभिः पठितं। ततः वियज्जगत् सकृत् शकृत् पृषत् छकृद्यत्कृत् उदश्वितः इति अग्रिमं सूत्रं पठितं। वियत् इत्यादयः एते शब्दाः नपुंसकलिङ्गे भवन्ति। अत्र च सामान्येन प्रकृतिप्रत्ययविभागचिन्तनमपि कृतम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र आहवसङ्ग्रामौ पुंसि एतयोर्युद्धाविधायिकत्वान् नपुंसकत्वे प्राप्ते एवमादिशब्दोऽपि फलजातिरिति फलोपादानात् वृक्षपरस्यामलकीशब्दस्य स्त्रीत्वेऽपि नक्षतिः। हरितकीति हरितक्याः फलानि हरितक्यः हरितक्यादिषु व्यक्तिः इति स्त्रीत्वाभिधानात् इति एतावत्पर्यन्तं व्याख्याभागञ्च वयं पठितवन्तः इति एतावान् विशेषः गते पाठे प्रवृत्तः। अयं लिङ्गानुशासनस्य नवमः नपुंसकलिङ्गाधिकाराख्यस्य अवान्तरप्रकरणस्य च तृतीयः पाठः अस्मत्क्रमे सम्पन्नः अभूत्। अधुना तावत् लिङ्गानुशासनमित्याख्यस्य प्रकरणस्य दशमः, नपुंसकलिङ्गाधिकाराख्यस्य अवान्तरप्रकरणस्य च चतुर्थः पाठः अत्र आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना अस्माभिः पठ्यते। तच्च भवत्येवम्। तत्सूत्रं यद्यपि गतपाठे पठितं तथापि सकृत् पठ्यते। नवनीतावतानानृतामृतनिमित्तवित्त चित्तपित्तव्रतरजतवृत्तफलितानि इति एते शब्दाः अत्र अस्माभिः पठिताः पठ्यन्ते। नवनीतादीनाम् अत्र इतरेतरयोगद्वन्द्वः भवति। तत्र नपुंसकं लिङ्गम् इति एतद्वयम् अनुवर्तते। नवनीयते अनेन इति विग्रहे नव इति उपपदे सति णीयप्रापणे इति धातोः क्तप्रत्ययः भवति। नवनीति इति शब्दः सिद्धः भवति। अवतान इति अवपूर्वकात् तनुविस्तारे इति धातोः कहीं प्रत्ययः सति अवतानशब्दः सिद्धः भवति। न ऋतम् अनृतम् इति समासे ऋधातोः क्तप्रत्ययः सति च अत्र ऋतशब्दः सिद्धः भवति। अनृतशब्दः इत्थं सिद्ध्यते। अमृत इत्यत्र न म्रियन्ते अनेन इति विग्रहे न पूर्वकात् मृङ् प्राणत्यागिति धातोः तनि मृङ् भ्याङ्किच्चित्यनेन तन्प्रत्यये सति अमृतशब्दः सिद्धः भवति। ततः निमित्त इत्यत्र निपूर्वकात् निमिदासनेहने इति धातोः ईतः क्तः इति सूत्रद्वारा क्तप्रत्यये सति निमित्तशब्दः सिद्धः भवति। वित्तम् इति विद्ल लाभे इति धातोः वित्तोभोगप्रत्ययो इति विद्ल लाभे इति धातोः क्तप्रत्यये सति अयं शब्दः सिद्धः भवति। वित्तोभोगप्रत्ययोः इत्यनेन रदाभ्याम् इति प्राप्तं नत्वं प्रकृतेन भवति। ततश्च चित्तम् इत्यत्र चितिसंज्ञान इति धातोः नपुंसके भावे क्तः इत्यनेन क्तप्रत्यये सति चित्तशब्दः सिद्धः भवति। पित्तम् इत्यत्र अपिदीयते स्म इति विग्रहे दो अवखण्डने इति धातोः अथवा देङ्पालने इति धातोः वा तत्र निष्ठा नाम सूत्रद्वारा क्तप्रत्ययः प्रकृते भवति। अचोपसर्गार्थः इत्यनेन दास्थाने तु इति आदेशः भवति। भागुरिमते प्रकृते अपि इत्येतस्य अकारस्य लोपः भवति। पित्त इति शब्दः सिद्धः भवति। व्रीयवर्णे इति धातोः पृषिरञ्जिभ्याङ् इति उणादिसूत्रद्वारा अथ च प्रत्यये सति व्रतशब्दः सिद्धः भवति। रजत इत्यत्र रञ्जराग इति धातोः पृषिरञ्जिभ्याङ् इत्यनेन अथ च प्रत्यये सति रजतशब्दः सिद्धः भवति। पुनः ऋतुवर्तने इति धातोः नपुंसके भावे क्तः इत्यनेन क्तप्रत्यये सति वृत्त इति शब्दः सिद्धः भवति। ततः तत्र
आम् सर्वेषामपि एतेषां सूत्राणां नवनीतेत्यादिसूत्रद्वारा नपुंसकलिङ्गता ज्ञेया। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र सूत्रमस्ति श्राद्धकुलिशदैवपीठकुण्डभाण्डाङ्काङ्गादधिसक्थ्यास्यास्पदाकाशकण्वबीजानि। श्राद्धकुलिशदैवपीठकुण्डभाण्डाङ्काङ्गदधिसक्थ्यस्यास्यास्पदाकाशकण्वबीजानि। अत्र तदेव श्राद्धकुलिशदैवपीठकुण्ड अङ्क अङ्ग दधि सक्थि अक्षि आस्य आस्पद आकाश कण्व बीज एते शब्दाः नपुंसकलिङ्गे भवन्ति। नपुंसकं लिङ्गम् इति एतद्वयमत्र अनुवर्तते। अतः तत्र श्राद्धादयः एते शब्दाः नपुंसकलिङ्गे भवन्ति इति भावः। श्रद्धा अस्य अस्ति इति विग्रहे प्रज्ञाश्रद्धार्चाभ्योणः इत्यनेन प्रत्यये सति श्राद्धशब्दसिद्धः भवति। कुलिशे इति तत्र कुलौ शेते इति विग्रहे तत्र कुल इति उपपदे सति कुलि इति उपपदे सति शीं स्वप्ने इति धातोः अन्येभ्योपदृश्यते धातोः इति सूत्रद्वारा डप् प्रत्यये सति कुलिशशब्दः सिद्धः भवति। ततः दैव इत्यत्र देवादागतम् इत्यर्थे देवशब्दात् तदा आगतः इत्यनेन अणि सति दैवशब्दः सिद्धः भवति। दिवधातोः अचि च सति पचाद्यचि सति देवशब्दः च सिद्धः भवति। पीठ इत्यत्र पीठहिंसा संक्लेशनयोः इत्यनेन हरश्च इति सूत्रद्वारा घञ् प्रत्यये सति बाहुलकात् इकारस्य दीर्घे च सति पीठ इति शब्दः सिद्धः भवति। कुण्ड इति कुडिदाः इति धातोः हलश्च इत्यनेन घञ् प्रत्यये सति कुण्डशब्दः सिद्धः भवति। भाण्ड इति भणधातोः यमन्ताड्डः इत्यनेन प्रत्यये सति भाण्डशब्दः सिद्धः भवति। प्रज्ञादिभ्यश्च इत्यनेन अणि सति प्राज्ञ भाण्ड इति सिद्धं भवति। ततः अकिलक्षण इति धातोः हलश्च इति सूत्रेण घञ् प्रत्यये सति अङ्कशब्दः सिद्धः भवति। ततः अङ्गति इत्यत्र अगिगतौ इति धातोः पचाद्यचि सति अङ्गशब्दः सिद्धः भवति। दधधारणे इति धातोः सर्वधातुभ्यः इन् इत्यनेन इन् प्रत्यये सति दधिशब्दः सिद्धः भवति। संगे इति धातोः असिसञ्जिभ्यां थिन् इत्यनेन थिन् प्रत्यये सति सक्थिशब्दः सिद्धः भवति। अक्षि इति अक्षुव्याप्तौ इति धातोः सर्वधातुभ्यः इन् इत्यनेन इन् प्रत्यये सति शब्दः सिद्धः भवति। आस्यम् इति आङ्पूर्वकात् स्यन्दु प्रसरण इति धातोः अन्येभ्यो दृश्यते इत्यनेन डप् प्रत्यये सति आस्य इति शब्दः सिद्धः भवति। ततः आस्पदम् इत्यत्र आङ्पूर्वकात् पदधातोः घ प्रत्यये सति आस्पद इति शब्दः सिद्धः भवति। आकाशमिति आसमन्तात् काशन्ते इत्यत्र इति विग्रहे आङ्पूर्वकात् काशधातोः हलश्च इत्यनेन घञ् प्रत्यये सति आकाशशब्दः सिद्धः भवति। कण्व इति कणगतौ इति धातोः तत्र क्वन् प्रत्यये सति द्रष्टव्यम् औणादिकं कुण् प्रत्ययः अथवा बाहुल्कात् वा द्रष्टव्यं तत्र कण्वशब्दः सिद्धः भवति। तत्र विपूर्वकात् जनी प्रादुर्भाव इत्यनेन उपसर्गे च संज्ञायाम् इत्यनेन सूत्रेण डप् प्रत्ययः भवति। वि इत्यस्य अन्येषामपि दृश्यते इत्यनेन दीर्घे सति बीज भवयोरभेदेन बीज इति शब्दः सिद्धः भवति। एते शब्दाः अत्र सन्ति येपि श्राद्धादयः एते नपुंसकलिङ्गे भवन्ति इति प्रकृतसूत्रस्य प्रतिपाद्यः विषयः। एतानि क्लीबे स्युः अत एव तत्र उक्तम् इति अयमस्ति अत्र विशेषः। ततः अग्रिमं सूत्रं पठामः। दैवं पुंसि च इति उच्यते। दैवमिति प्रथमान्तं भवति, पुंसि इति प्रथमाविभक्तेः एकवचनान्तं भवति, च इति अव्ययपदं भवति। पूर्वसूत्रे तत्र दैवशब्दः आगतः खलु नपुंसकलिङ्गे एव भवति। अस्य पुल्लिङ्गता अपि विधीयमाना प्रकृते वर्तते। अस्य प्रकृतिप्रत्ययविभागः तु पूर्वं दर्शितः एव। अतः दैवं दैवः देवादागतमित्यर्थे इति भावः इति अयं भवति अस्मिन् सूत्रे विशेषः। अधुना अग्रिमं सूत्रं वयं पश्यामः। अग्रिमं सूत्रं भवति धान्याज्यसस्यरूप्यपण्यवर्ण्यदृश्यहव्यकव्यकाव्य सत्यापत्यमूल्यशिक्यकुड्यमद्यहर्म्यतूर्यसैन्यानि इति। अत्र धान्यादयः एते शब्दाः भवन्ति। एतेषां शब्दानाम् इतरेतरयोगद्वन्द्वः भवति। एते शब्दाः नपुंसकलिङ्गस्थाः भवन्ति। नपुंसकं लिङ्गम् इति अनुवृत्तेः। अतः इदं धान्यम् इत्यादि इति उक्तं नाम इति एवं रीत्या अत्र
अन्येपि शब्दाः ये सन्ति तेषां नपुंसकत्वम् अवगन्तव्यम् इति भावः। धान्य इत्यत्र तत्र धाने साधुः इति विग्रहे धानशब्दात् यत् प्रत्ययः भवति तस्य तद् यत् प्रत्ययान्तः धान्य इति शब्दः सिद्धः भवति। तत्र धान् इति तु धनधातोः घयादिकं कृत्वा साधनीयः स्यात्। ततः आज्यम् इत्यत्र आङ्कुर्वात् अञ्जु धातोः अञ्जेश्चोपसङ्ख्यानम् इत्यनेन यक् प्रत्ययः भवति, आज्यशब्दः सिद्धः भवति। शसस्वप्ने इति धातोः माच्छाससि उभ्यो यः इत्यनेन यक् प्रत्ययः सस्य इति शब्दः सिद्धः भवति। ततश्च रूप्यमिति आहतं रूपम् अस्य इति विग्रहे रूप इति शब्दात् रूपादाहतप्रशंसयोर्यपित्यनेन यप् प्रत्ययः सिद्धः भवति। रूप इति धातुः औणादिकोऽपि भवति, तस्मात् रूपशब्दस्य सिद्धिः अपि अवगन्तव्या भवेत्। पण्य इत्यत्र पणव्यवहारे स्तुतौ च इति धातोः अवद्यपण्यवर्यागर्ह्यपणितव्या निरोधेषु इत्यनेन यत् प्रत्ययः सति पण्यशब्दः सिद्धः भवति। वर्ण्य इति तत्र वर्णधातोः यप् प्रत्ययः सति वर्ण्यशब्दस्य सिद्धिः तत्र द्रष्टव्या, अथवा कृत्यप्रत्ययः अपि अत्र भवितुमर्हति। धृष्य इत्यत्र दृशप्रसहन इति धातोः क्यपि सति दृश्यति शब्दः सिद्धः भवति। हव्यम् इति हुदानादनयोः इत्यनेन अचो यत् इति यच प्रत्ययः सति हव्यशब्दः सिद्धः भवति। कव्यम् इति कुशब्दे इति धातोः अचो यत् इत्यनेन यत् प्रत्ययः सति कव्यशब्दः सिद्धः भवति। कवेः कर्म इति विग्रहे गुणवचनं ब्राह्मणादिभ्यः कर्मणि च इत्यनेन श्ञैः सति काव्यशब्दः सिद्धः भवति। ततः सत्यशब्दात् तत्र साधुः इत्यनेन सूत्रेण यत् प्रत्ययः सति सत्यशब्दः सिद्धः भवति। न पतन्ति पितरः अनेन इत्यर्थे तत्र अज्ञादयश्च इत्यनेन यत् प्रत्ययान्ततया पत्यशब्दः निपात्यते। मूल्य इति तु मूलशब्दात् नव्यधर्म इत्यादि सूत्रद्वारा यत् प्रत्ययः सति मूल्य इति शब्दः सिद्धः भवति। शिक्य इति संसृ अवसृंसने इति धातोः संस्रेः शिः कुटुकिच्च इति इत्यनेन सूत्रेण यत् प्रत्ययः भवति धातोः शि इति आदेशः भवति। अपि च कुडागमः च भवति, शिक्यशब्दः सिद्धः भवति। कुट्यान् साधु इत्यनेन कुड्यान् साधुः इत्यनेन कुड् इति शब्दात् वृषोदरादित्वात् यत् प्रत्ययः, अपि च टकारस्य डकारः तत्र साधु इत्यनेन यत् प्रत्ययः प्रषोदरादित्वात् टकारस्य डकारः कुड्यम् इति, वस्तुतः कुट्याम् इति विग्रहः कर्तव्यः। ततः मद्यम् इत्यत्र मदी हर्षग्लेपनयोः इत्यनेन ण्यत् इति प्रत्ययः भवति। ततः हर्म्यम् इत्यत्र हरति मनः इति हरणे इति धातोः अज्ञादयश्च इत्यनेन यत् प्रत्ययः मूढागमश्च भवति, निपात्यते, हर्म्यशब्दः सिद्धः भवति। तुरी गति त्वरण हिंसनयोः इति धातोः रुहरोर्ण्यत् इत्यनेन णित् प्रत्ययः सति तूर्यशब्दः सिद्धः भवति। सेनायाः वा इत्यनेन सूत्रेण णिप्रत्ययः सति सेनाशब्दात् णिप्रत्ययः सति सेनाशब्दः सिद्धः भवति इति एतावान् विशेषः अत्र प्रत्यय पूर्वकतया अस्माभिः स्मृतः। धान्याज्येति सूत्रद्वारा तु प्रकृते नपुंसकलिङ्गता एव इत्येव अत्र द्रष्टव्यं सम्यक् इति अस्ति। ततः इदानीं नपुंसकाधिकारप्रकरणस्यास्य अन्तिमं सूत्रम् अधुना वयं पठामः। अन्तिमं सूत्रं भवति, मूले सूत्रं वयं द्रष्टुं शक्नुमः। तत्र द्वन्द्वबर्हदुःखबडिशपिच्छबिकुटुम्बकवच वरशरवृन्दारकाणि इति प्रथमाविभक्तेः बहुवचनान्तम् इदं पदं भवति। तत्र द्वन्द्वबरह दुःख बडिश पिच्छ बिम्ब कुटुम्ब कवच वर शर वृन्दारक एते शब्दाः अत्र भवन्ति। प्रकृते तत्र नपुंसकं लिङ्गम् इति च अनुवर्तते। द्वन्द्वादयः इति शब्दाः नपुंसकलिङ्गे भवन्ति इति सूत्रस्य अर्थः भवति। अपि च अन्तिममिदं न उपान्तिममिदं सूत्रं वर्तते। तत्र द्वौ इति विग्रहे द्वन्द्वं रहस्यमर्यादावचनव्युत्क्रमण यज्ञपात्रप्रयोगाभिव्यक्तिषु इति सूत्रद्वारा द्विशब्दस्य द्वित्वं पूर्वपदस्य अन्त्यस्य इकारस्य स्थाने अम् इति आदेशः, उत्तरपदस्य द्वितीयस्य इकारस्य स्थाने अकारादेशः च निपात्यते, द्वन्द्व इति शब्दः सिद्धः भवति। ततः तत्र बर्ह इति शब्दः भवति। तत्र बृहवृद्धौ इति धातोः
पचाद्यचिति बरः शब्दः सिद्धः भवति दुःखतत्क्रियायामिति ण्यन्तात् पचाद्यचिति दुःखशब्दः सिद्धः भवति बडिशम् इति व्युत्पन्नं प्रातिपदिकम् अथवा प्रकारान्तरेणापि अत्र प्रकृतिप्रत्ययविभागः द्रष्टव्यः अयं शब्दः अपि च पिच्छ इत्यत्र पिच्छकुट्टने इति धातोः पचाद्यचिति पिच्छशब्दः सिद्धः भवति ततः बिम्ब इत्यत्र विगतौ इति धातोः उल्वादेश्चितेन यत् बत् इति प्रत्ययः भवति धातोः ह्रस्वः वकारस्य वकारादेशादिकं निपात्यते बिम्बशब्दः सिद्धः भवति ततः बिम्ब इति खलु अपि च अत्र मकारः यः लब्धः अस्ति सोऽपि अत्र निपातनेनैव अवगन्तव्यः उल्वादेश्च इत्यत्र एवं खलु कुटुम्ब इत्यत्र कुटुम्बधारणे इति धातोः पचाद्यचिति कुटुम्बशब्दः सिद्धः भवति कवचित्यत्र कं वातं वञ्चयति इत्यर्थे वञ्चु गतौ नाम क उपपदे वञ्चु गतौ इति धातोः मूलविभुजादित्वात् मूलविभुजादिभ्यः कः इत्यनेन कप्रत्ययः भवति वरम् इत्यत्र व्रीवर्ण इति धातोः ग्रहवृद्धिनिश्चिकमश्चिति सूत्रद्वारा अप्रत्ययति तत्र वरम् इति शब्दः सिद्धः भवति शरम् इत्यत्र श्रूहिंसायाम् इति धातोः पचाद्यचिति शब्दः सिद्धः भवति वृन्दारकम् इति तत्र शृङ्गवृन्दाभ्याम् आरकन् इत्यनेन आरकप्रत्ययः नाम वृन्दशब्दात् आरकन् प्रत्ययान्तः अयं शब्दः सिद्धः भवति ततः अस्मिन् सूत्रे अयमेव विशेषः सर्वेपि शब्दाः प्रकृते बर्हदुःखेत्यादिसूत्रद्वारा नपुंसकलिङ्गस्थाः भवन्ति इति भावः ततः अधुना अन्तिमं सूत्रमस्य प्रकरणस्य पठामः सूत्रं भवति अक्षमिन्द्रिये इति अक्षमिति प्रथमाविभक्तेः एकवचनान्तं भवति इन्द्रिये इति सप्तमीविभक्तेः एकवचनान्तं भवति नपुंसकं लिङ्गम् इति एतद्वयम् अनुवर्तते इन्द्रियार्थे गम्यमाने अक्षशब्दः नपुंसकलिङ्गे भवति इति उच्यते व्याख्याता अत्र कथयति तत्र रथाङ्गौ मा भूत् अस्तु तत्तु पश्चात् एवं तर्हि अक्ष इत्यत्र अक्षुव्याप्तौ इति धातोः पचाद्यचि सति अक्ष इति शब्दः सिद्धः भवति सः अत्र नपुंसकलिङ्गभूतः भवति इति अतः इन्द्रियविशेषार्थे अयं शब्दः नपुंसकलिङ्गे अक्षं प्रत्युदाहरणं प्रस्तूयते इन्द्रिये किं रथाङ्गादौ मा भूत् व्याख्याता कथयति आदिना देवनाक्षपरिग्रहः इति रथाङ्गादौ नाम देवनाक्षादौ च न भवेत् इति देवनाक्षशब्दः प्रायः तदेव इन्द्रियभिन्न अक्षार्थे प्रयुज्यते इति तत्रापि न भवेत् तस्यापि परिग्रहः प्रकृते आदिग्रहणेन भवति एतदर्थम् इन्द्रियग्रहणं वर्तते इति भावः इति तत्र एतावान् विशेषः अस्मिन् सूत्रे भवति एवञ्च प्रकृते एव तत्र अस्माकं क्रमे अस्य नपुंसकाधिकारप्रकरणस्य चतुर्थः पाठः सम्पन्नः भवति मुख्यधारायां पाठः तु दशमः जायमानः एव अस्ति सम्यक् इदानीं वयम् अग्रिमम् अधिकारम् अत्र आरभामहे स्त्रीपुंसाधिकारः अग्रिमः अधिकारः भवति तत्र अस्य स्त्रीपुंसाधिकारस्य प्रथमः पाठः अस्माकं क्रमे आरब्धः भवति तत्र आदिमं सूत्रं पश्यामः स्त्रीपुंसयोः इत्युच्यते एवं खलु तर्हि स्त्रीपुंसयोः इति सप्तमी विभक्तेः द्विवचनान्तता प्रकृते भवति स्त्री च पुमाञ्च एवं खलु स्त्री च पुमाञ्च स्त्री पुंस इत्येतत् शब्दद्वयं भवति खलु तर्हि कथं स्त्रीपुंसयोः पुंसशब्दः तु सकारान्तः स्त्रीपुंसोः इति खलु वक्तव्यम् इति चेत् अचतुर सुचतुर इत्यादि सूत्रद्वारा प्रकृतसमासान्तः अच् प्रत्ययः निपात्यते अतः स्त्रीपुंसयोः इति वत् उच्यते यथा सीतारामयोः इति वदामः तद्वत् सम्यक् अधिकारोऽयं नाम स्त्रीपुंसाधिकारे अयम् अधिकारः नाम स्त्रीपुंसाधिकारः इति
लघीयः प्रकरणं यद् वर्तते तत्र अयम् अधिकारः सम्बध्यते इति भावः। ततः अग्रिमं सूत्रं पश्यामः। नाम अर्थः कः? नाम प्रकृते विद्यमानाः शब्दाः अस्मिन् प्रकरणे ये पठिताः वर्तन्ते ते शब्दाः स्त्रीलिङ्गे अपि भवन्ति, पुल्लिङ्गे अपि भवन्ति इति भावः। तर्हि प्रकरणस्यास्य प्रथमं सूत्रं वयम् अधुना पठामः। व्याख्याता कथयति अधिकारोऽयं नपुंसके चेति नपुंसकञ्च इति। अस्तु, तद् अग्रे आगमिष्यति वा इति। अग्रे आगमिष्यति, अग्रिमसूत्रे आगमिष्यति। तर्हि सूत्रं वयं पठामः। द्वितीयं सूत्रम् अत्र पठामः। गोमणि यष्टि मुष्टि पाटलि वस्ति शाल्मलि त्रुटि मसि मरीचयः एते शब्दाः पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति भावः। गो मणि यष्टि मुष्टि पाटलि वस्ति शाल्मलि त्रुटि मसि मरीचि एतेषाम् अत्र इतरेतरयोगद्वन्द्वः अवगन्तव्यः। यमयं वा गौः इत्युक्तं खलु। गमेरडोः इति सूत्रद्वारा गम् धातोः डो प्रत्ययस्य गोशब्दः सिद्धः भवति। मणिः मणशब्दे इति धातोः सर्वधातुभ्यः इन् इत्यनेन इन् प्रत्ययः सति मणि इन् प्रत्ययः सति अणिशब्दः सिद्धः भवति। ततः अयं यष्टिः इयं यष्टिः नाम यष्टिशब्दः अग्रे दत्तः खलु। तत्र यक्षपूजा यजदेवपूजा सङ्गतिकरणदानेषु इति सूत्रात् क्तिचिक्तौ संज्ञायाम् इत्यनेन क्तिच् प्रत्ययः सति वृश्च इत्यनेन षत्वे सति श्रुत्वादिकञ्च कृते श्रुत्वादिके च कृते यष्टिशब्दः सिद्धः भवति। मुष्टि इत्यत्र मुषस्ते इति धातोः स्त्रियाङ्क्तिन् इत्यनेन क्तिन् प्रत्ययः सति शब्दः सिद्धः भवति। पटकतौ इति धातोः घञ् प्रत्ययः सति पाठशब्दः सिद्धः भवति। पाठन् लात् इति विग्रहे उपपदसमासे बाहुल्कातौणादिके डिप् प्रत्ययः सति पाठति शब्दः सिद्धः भवति। वस्ति इत्यत्र वस आच्छादन इति धातोः वसे स्तिः इत्यनेन तिप् प्रत्ययः भवति। अयं शाल्मलिः इति अथवा इयं शाल्मलिः इति प्रयोगः इति विवक्षते तर्हि तत्र अव्युत्पन्नप्रातिपदिकत्वम् अस्य द्रष्टव्यम् अथवा प्रकृतिप्रत्ययकल्पना चिन्तनीया। तदनन्तरं त्रुटि इत्यत्र त्रुटच्छेदने इति धातोः इगुपतज्ञातकित् इत्यनेन औणादिकेन सूत्रेण इण प्रत्ययस्य त्रुटिशब्दः सिद्धः भवति। ततः मसि इत्यत्र मसि परिणामे इति धातोः सर्वधातुभ्यः इन् इत्यनेन मसि शब्दः सिद्धः भवति। ततः मरीचि इत्यत्र म्रियते पापराशिर्यस्मिन् इति विग्रहः भवति। तत्र मृङ् प्राणत्यागे इति धातोः मृकणिभ्याम् ईचिः इत्यनेन ईचि प्रत्ययस्य मरीचि इति शब्दः सिद्धः भवति। एवञ्च सर्वेपि एते शब्दाः तत्र इयं गौः अयं गौः इति उभयथा अपि प्रवर्तन्ते इति भावः। नपुंसकलिङ्गस्य तु अत्र विषयः न भवति इत्यपि अवधानं वयं कुर्याम इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रे सूत्रं वर्तते मृत्युसीधुकर्कन्धु किष्कुकण्डुरेणवः एते भवन्ति। मृत्युसीधु कर्कन्धु किष्कु कण्डु रेणु समीचीनम्। अत्र मूले एकमुदाहरणं दत्तम् इयमयं वा मृत्युः इति। सम्यक् प्रकृतिप्रत्ययविभागं सर्वस्यापि शब्दस्य पश्यामः। मृङ् प्राणत्याग इति धातोः भुजि मृङ्भ्यां युक्त्युक्तौ इत्यनेन च्युक् प्रत्ययः सति मृत्युप्रत्ययः सिद्धः भवति। सीधु इत्यत्र शिधुकत्याम् इत्यनेन उप्रत्ययः प्रचोदरादिने यथोपदिष्टम् इत्यनेन दीर्घे सति सीधुशब्दः सिद्धः भवति। ततः कर्कन्धु इत्यत्र कर्काणामन्धु इति विग्रहे तदेव अत्र शकन्धुहादिषु पररूपं वाच्यन्तेन पररूपं भवति। सम्यक् अन्धु इति ऊर्ध्वधारणपोषणयोः इति धातोः अन्धु दृम्भु इति उणादिसूत्रद्वारा दीर्घान्तः तत्र ह्रस्वान्तो वा कर्कन्धु इति शब्दः निपात्यते। सम्यक् पूर्वपदत्वेन तु कर्क इति अस्ति एव। अतः प्रकृते तत्र कर्कन्धु इति शब्दः यः अस्ति तस्य प्रकृतसूत्रेण स्त्रीत्वम् अपि नपुंसकलिङ्गत्वमपि उच्यते। ततः किष्कुः इति अस्ति। कै शब्दे इति धातोः मृगिवादयश्चित्तेनेन कुप्रत्ययः भवति। धातोः किष्क इति आदेशश्च भवति। ततः कण्डु इत्यत्र कडिमदने इति धातोः कडिमदे इति धातोः मृग्यवादिभ्यश्चित्तेनेन कुप्रत्ययः सति शब्दः सिद्धः भवति।
रेणु इति री शीलेषणयोः इति धातोः अजिवृरीभ्यान् इत्यनेन णुप्रत्ययः भवति। अतः तत्र रेणुशब्दः सिद्धः भवति णुप्रत्यये सति खलु। एते सर्वेपि शब्दाः स्त्रीलिङ्गे अपि भवन्ति, नपुंसकलिङ्गे पुल्लिङ्गे अपि भवन्ति, स्त्रीलिङ्गे अपि भवन्ति इति भावः। इयमयं वा मृत्युः इति पूर्वं यथा उक्तं तद्वत् प्रकृते अपि तत्र न क्षन्तव्यम्, इदमेव खलु एतत् सूत्रमेव अस्माभिः खलु पठ्यमानं वर्तते। अतः अयमेव वा मृत्युः इति यथा प्रथमम् उदाहरणं पठितं तद्वत् इयं सीधुः अयं सीधुः इति तत्र यथायथं प्रयोगः सर्वेपि व्यवहर्तव्यः, ज्ञातव्यः इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रिमसूत्रे तत्र अग्रिमं सूत्रं भवति एवं गुणवचनम् उकारान्तं नपुंसकञ्च इत्युच्यते। गुणवचनम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। गुणं वक्ति इति गुणवचनं, ततश्च उकारान्तः तत्र उकारान्तः अन्ते यस्य तम् एवम् उकारान्तम् एवं विग्रहज्ञेयः स्त्रीपुंसयोः इति लिङ्गम् इति च प्रकृते अनुवर्तते। स्त्रीपुंसयोः नाम सः अधिकारः वर्तते यस्य प्रकृते अनुवर्तनं वर्तते। तर्हि सूत्रस्य अर्थः कः भवति? तत्र मूले कथयति त्रिलिङ्गम् इत्यर्थः, नाम त्रयोपि लिङ्गाः प्रकृतसूत्रेण भवन्ति, परन्तु केषाम् उकारान्ताः गुणवाचकाः शब्दाः ये वर्तन्ते ते त्रिषु अपि लिङ्गेषु भवन्ति। पटुः पट्टुः पट्वी, पटुः पट्वी इति त्रिधः अपि अत्र प्रयोगाः भवन्ति। पट गतौ इति धातोः तत्र ण्यन्तात् पाठि इति धातुः सम्पद्यते, ततः फलिपाटि नमिमनि जनाम् इत्यादि सूत्रद्वारा उप्रत्ययः धातोः ह्रस्वः तत्र पठि इति शब्दः सिद्धः भवति। गुणवचनम् उकारान्तं नपुंसकञ्च प्रकृतसूत्रेण तु प्रकृते नाम तत्र त्रिलिङ्गता विधीयते। नपुंसक इति दलनिवेशेन प्रकृते पुल्लिङ्गता, स्त्रीलिङ्गता, नपुंसकलिङ्गता च तत्र भवति इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रमत्र पठामः। अग्रिमं सूत्रं भवति एवम् अपत्यार्थस्तद्धिते इति। अपत्यार्थः अग्रिमम् अपि च अन्तिमं सूत्रं वर्तते स्त्रीपुंसाधिकारस्य इदम्। एवं खलु किमुच्यते? अपत्यार्थस्तद्धिते, एवं खलु अपत्यार्थतद्धिते इति पाठः मम सविधेपि दृश्यमानः वर्तते। अन्यत्र पाठं पश्यामि चेत् तत्र अपत्यास्तत्तद्धिते इत्यपि अस्ति दृश्यमानं। भवतु नाम यः कोऽपि पाठः स्यात् अत्र मुख्यः विषयः कः अस्ति इति तु द्रष्टव्यं वर्तते। ततः तत्र अपत्यार्थः नाम तद् प्रकरणे अपत्यार्थे ये प्रत्ययाः विहिताः भवन्ति तदन्ताः शब्दाः स्त्रीलिङ्गे पुल्लिङ्गे च भवन्ति। स्त्रीलिङ्गे अपि भवन्ति, पुल्लिङ्गे अपि भवन्ति। औपगवः औपगवी नाम विशेषनिघ्नत्वं भवति इति भावः। तर्हि उपगोः अपत्यं भवान् इत्यस्मिन् अर्थे तत्र और्गुणः इत्यनेन क्षन्तव्यः अण इति प्रत्ययः भवति। केन? तस्यापत्यम् इत्यनेन ततः और्गुणः अवादेशः इत्यादिकं सर्वं कृत्वा औपगवः इति सिद्धः भवति। स्त्रीत्वविवक्षायां तु औपगवी इति अण्णन्तलक्षणे टापि सति अयमपि शब्दः सिद्धः भवति इति भावः। ततः कथयति इति स्त्रीपुंसाधिकारः। अयमत्र स्त्रीपुंसाधिकारः सम्पन्नः वर्तते। एवञ्च स्त्रीपुंसाधिकारस्य एकः एव प्रथमः अद्वितीयः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अधुना वयम् अग्रिमस्य प्रकृते अधिकारस्य आरम्भं कुर्मः। तत्र मूले उक्तं खलु तत्र पुंनपुंसकाधिकारः। एतावता अस्माभिः स्त्रीपुंसाधिकारः, इदानीं पुंनपुंसकाधिकारः नाम अस्मिन् अधिकारे ये शब्दाः पठिताः ते पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति अत्र अस्माभिः अवगन्तव्यम्
भवति। अस्य पुंनपुंसकाधिकारः इति अवान्तरप्रकरणस्य प्रथमः पाठः अयम् आरब्धः भवति। पश्यामः। तर्हि तत्र अधिकारसूत्रं क्रियते। पुंनपुंसकयोः, यथा पूर्वमुक्तं खलु, स्त्रीपुंसयोः तद्वत् प्रकृते पुंनपुंसकयोः इति अस्ति। तत्र पुमाञ्च नपुंसकञ्च पुंनपुंसके तयोः पुंनपुंसकयोः इति सप्तमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। अधिकारसूत्रं भवति अस्मिन् समग्रे प्रकरणे। अस्य तत्र अग्रे प्रवृत्तिः भवति। अत्र प्रथमं सूत्रं नाम द्वितीयं सूत्रं पठामः। सूत्रं भवति एवं: घृतभूतमुस्त क्ष्वेलितैरावत पुस्तकबुस्तलोहिताः। घृतभूतमुस्तक्ष्वेलितैरावत पुस्तकबुस्तलोहिताः, एते शब्दाः अत्र वर्तन्ते। सम्यक्। तर्हि पुंनपुंसकयोः इति लिङ्गम् इति एतद्वयम् अधिकारभूतमत्र अनुवर्तते एव। अर्थः स्पष्टः अस्ति। घृतादयः एते शब्दाः पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति भावः। अतः अयं घृतः इदं घृतम् इति उभयथापि अत्र प्रयोगः अवगन्तव्यः। सम्यक्। तर्हि तत्र घृतशब्दः घृ क्षरणदीप्त्योः इति धातोः अञि घृसिभ्यक्तः इत्यनेन कृतप्रत्ययः सिद्ध्यति। भूसत्तायाम् इति धातोः गत्यर्थाकर्मकश्लेषशिङ् इत्यादि सूत्रद्वारा कृतप्रत्ययः सति भूतशब्दः सिद्धः भवति। ततः मुस्त इति मुस्तसङ्घाते च इति धातोः पचाद्यचि मुस्तशब्दः सिद्धः भवति। ततः ईक्षिडा स्नेहनमोचनयोः इति नाम क्षिड् इति धातोः ईतक्तः इत्यनेन कृतप्रत्ययः भवति। तस्य इडागमः डलयोरभेदत्वात् क्षेल् इति शब्दः सिद्धः भवति। ततः ऐरावत इरा उदकानि सन्ति अस्मिन् इति विग्रहे तत्र इराशब्दात् मतुप्रत्ययः सति इरावती इति साध्यते। इरावत्यां भवः तत्र इत्येतस्मिन् अर्थे तत्र भव इत्यनेन सूत्रेण अणप्रत्ययः सति ऐरावतशब्दः सिद्धः भवति। ततः पुस्तक इति पुस्त इति शब्दात् स्वार्थैकं प्रत्यये सति पुस्तकशब्दः सिद्धः भवति। पुस्तकशब्दस्य व्युत्पन्नप्रातिपदिकत्वं विचारणीयं। ततः बुस्त इत्यत्र बुस उत्सर्ग इत्यनेन इति धातोः क्तप्रत्ययः सति बुस्तशब्दः सिद्धः भवति। रुहधातोः रुहेरश्चलो वा इत्यनेन इतन् प्रत्ययः सति लोहितशब्दः सिद्धः भवति। एवञ्च एते सर्वेपि शब्दाः पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति भावः। ततः अग्रे अग्रिमं सूत्रं पठामः। व्याख्याता सद्यः किमपि न वदन्नस्ति। सूत्रं भवति तत्र शृङ्गार्घनिदाघोद्यमशल्यदृढाः। शृङ्ग अर्घ निदाघ उद्यम शल्यदृढ एते शब्दाः तत्र पुल्लिङ्गे नपुंसकलिङ्गे अपि भवन्ति। पुंनपुंसकयोः लिङ्गम् इति च अधिकारत्वात् अयं शृङ्गः इदं शृङ्गम् इति उभयथा अपि भवति इति। सम्यक्। ततः अत्र प्रथमः शब्दः भवति शृङ्ग इति। श्रुहिंसायाम् इति धातोः शृणातेर्हरस्वश्च इत्यनेन गणप्रत्ययः सति अयं शब्दः सिद्धः भवति। अर्घ इति अर्हपूजायाम् इत्यनेन हरश्च इत्यनेन सूत्रेण घञप्रत्ययः सति न्यङ्क्वादिनाम् इत्यनेन हकारस्य कुत्वेन कुत्वभूतेन घकारेण अर्घ इति शब्दः सिद्धः भवति। ततः निदाघ इत्यत्र निपूर्वकात् दह भस्मीकरण इति धातोः हरश्च इत्यनेन घञप्रत्ययः सति निदाघ इति शब्दः सिद्धः भवति। ततः तत्र उद्यम इत्यत्र उत्पूर्वकात् यम धातोः भावे घञप्रत्ययः सति उद्यमशब्दः सिद्धः भवति। ततः शल्य इत्यत्र शलगतौ इति धातोः अज्ञादयश्च इत्यनेन यत्प्रत्ययः सति शल्यशब्दः सिद्धः भवति। ततः दृढ इति दृढ वृद्धौ इति धातोः दृढस्थूलबलयोः इति सूत्रद्वारा क्तप्रत्ययान्ततया निपात्यते अयं शब्दः च इत्थं सिद्धः भवति। अतः
एतावान् अस्मिन् सूत्रे विशेषः भवति। अग्रिमं सूत्रं वयं पश्यामः। अग्रे सूत्रं वर्तते व्रजकुञ्जकुथकूर्चप्रस्थदर्पार्भ दर्पार्भार्धर्च दर्भपुच्छः। पुनः पठामि। व्रजकुञ्जकुथकूर्चप्रस्थदर्पार्भार्धर्च दर्भपुच्छाः। के शब्दाः? व्रज, कुञ्ज, कुथ, कूर्च, प्रस्थ, दर्प, अर्भ, अर्धर्च, दर्भ, दर्प पूर्वमस्ति, दर्भ इति अनन्तरमस्ति। पुच्छ एते शब्दाः पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति। अयं वज्रः, इदं वज्रम् इति एकम् उदाहरणं प्रस्तुतं वर्तते। इति अयं विशेषः प्रकृते वज्रशब्दः वज्रगतौ इति धातोः पचाद्यजि सति सिद्ध्यति। ततः तत्र कुञ्जशब्दः कौ अजनि इति विग्रहे कु इति उपपदे जनि प्रादुर्भाव इति धातोः सप्तम्यां जने रड इत्यनेन डप् प्रत्ययः सति कुजशब्दः भवति। मुमागमश्च अत्र भवति। कुञ्ज इति साध्यते। सम्यक्। ततश्च कुथ इति शब्दः मुमागमः द्रष्टव्यः। बाहुलकात् वा तस्य प्रवृत्तिः द्रष्टव्या कुञ्ज इत्यत्र। परन्तु धातुः कः? नैव धातुः न, कुपूर्वकात् जनधातुः अत्र स्वीकृतः वर्तते। कुजि इति धातुः कोऽपि अस्ति यदि तर्हि तु इदित्वा नुं स्यात्, परन्तु धातुः द्रष्टव्यः। अस्तु। कुथ इत्यत्र कुथपूतिभावे इति धातोः इगुतज्ञाप्रीगिरः इत्यनेन कप्रत्ययः सति कुथ इति शब्दः सिद्धः भवति। ततः कूर्च इति कुर धातोः औणादिकात् चट् इति प्रत्ययः सति कूर्च इति शब्दः सिद्धः भवति। प्रस्थ इति प्रपूर्वकात् ष्ठागतिनिवृत्तो इति धातोः घञर्थकविधानम् इति वार्तिकेन कप्रत्ययः सति आलोपादिकं कृत्वा प्रस्थशब्दः सिद्धः भवति। दर्प इति दृपहर्षमोहनयोः इति धातोः हरश्चित्यनेन घञ् प्रत्ययः सति दर्पशब्दः सिद्धः भवति। ततः अर्भ इति तत्र ऋगतौ इति धातोः अर्ति गृभ्यां भन् इत्यनेन भन् प्रत्ययः सति सिद्धः भवति। ऋचः अर्धम् इति विग्रहे अर्धर्च इति शब्दः सिद्धः भवति। तत्र पुनश्च दर्भ इति दृभीग्रन्थे इति धातोः हलश्च इत्यनेन घञ् प्रत्ययः सति दर्भशब्दः सिद्धः भवति। पुच्छ इति पुच्छप्रमाद इति धातोः पचाद्यचि सति पुच्छ इति शब्दः च सिद्धः भवति इति। तदनन्तरम् अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रिमं सूत्रं पठामः। कबन्धौषधायुधान्ताः इति भवति अग्रिमं सूत्रं। तत्र कबन्ध, औषध, आयुध, अन्त एते शब्दाः प्रकृते तत्र स्पष्टम् इति उक्तं। नाम नपुंसकलिङ्गे पुंलिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति। सम्यक्। अयं कबन्धः इदं कबन्धम् इति उभयतः अपि भवति। कं बध्यते छिद्यते इति विग्रहे कपूर्वकात् बन्ध इति नाम क तत्र शब्दविशेषः। बन्धने इति धातोः घञ् प्रत्ययः अस्ति, कबन्धशब्दः सिद्धः भवति। ततः ओषध इति शब्दः वर्तते खलु। तर्हि तत्र ओषधेर्जातु इति सूत्रद्वारा ओषधिः शब्दात् अण् प्रत्ययः सति ओषधि इति शब्दः सिद्धः भवति। ओष इति उपपदे धा धातोः कि प्रत्ययः सति ओषधि शब्दः सिद्धः स्यात्। औणादिकः अस्ति प्रायः इति चिन्तयामि स्त्रीलिङ्गे। आयुध इति आङ्पूर्वकात् युध धातोः युधसम्प्रहारे घञर्थकविधानम् इत्यनेन कप्रत्ययः सति आयुधशब्दः सिद्धः भवति। ततः अन्तशब्दः एवं खलु। अतिबन्धने इति सूत्रद्वारा भावे घञ् प्रत्ययः अस्ति, अन्तशब्दः सिद्धः भवति। तदनन्तरं तत्र अग्रिमं सूत्रमधुना पश्यामः। नाम सर्वेपि शब्दाः कबन्धौध इति गतसूत्रे सर्वेपि शब्दाः ये सन्ति ते तदेव पुल्लिङ्गे अपि नपुंसकलिङ्गे अपि भवन्ति। एवमेव अग्रिमसूत्रेण अपि उच्यमानं वर्तते। दण्डमण्डखण्ड शवसैन्धव पार्श्वाकाश कुशकाशाङ्कुशकुलिशाः एते नाम के शब्दाः? दण्ड, मण्ड, खण्ड, शव, सैन्धव, पार्श्व, आकाश, कुश, काश, अङ्कुश, कुलिश एते अत्र शब्दाः भवन्ति इति भावः। समीचीनम्। एते पुन्नपुंसकयोः स्युः इति उच्यमानं वर्तते। तत्र अग्रे उच्यते कुशो राम
सुते दर्भे योक्त्रे द्वीपे कुशञ्जले इति मध्ये कुशशब्दः आगतः खलु। साक्षात् तत्रैव विचारम् आरब्धवान् अस्ति एषः। परन्तु ततः पूर्वमत्र अन्येपि शब्दाः सन्ति, तेषामपि प्रकृतिप्रत्ययविभागं पश्यामः। तत्र नाम दण्डशब्दः, दण्डः दण्डमिति उभयथापि उच्यते। दण्डनिपातनित्यनेन पचाद्यचि सति अयं शब्दः सिद्धः भवति। तदनन्तरं मण्डशब्दः भवति। मणिभूषायामिति धातोः पचाद्यचि सति अयं शब्दः सिद्धः भवति। खण्ड इति खडिभेदनिति धातोः अकर्तृचकारके संज्ञायामित्यनेन नहि प्रत्ययसिति शब्दः सिद्धः भवति। शव इति शवगतौ इति धातोः पचाद्यचि सति शब्दः सिद्धः भवति। सैन्धव इति सिन्धुषु भवः इत्यर्थे, सिन्धुशब्दात् तत्र भवः इत्यर्थे अणप्रत्ययसिति सैन्धवशब्दः सिद्धः भवति। पार्श्व इति तत्र स्पर्शनिति धातोः स्पृशेः श्वन् शुणौ पृचा इति शुण इति प्रत्ययः भवति। तस्य श्व इति अवशिष्यते। धातोः पृ इति आदेशः भवति। वृद्ध्यादिविधानं कृत्वा पार्श्व इति शब्दः सिद्धः भवति। आकाश इत्यत्र आपूर्वकात् काश्रुदीप्तौ इति धातोः हलश्चैत्यनेन नहि प्रत्ययसिति आकाशशब्दः सिद्धः भवति। कुश इति तु कौशेते इति विग्रहे तत्र कुपूर्वकात् शीं स्वप्न इति धातोः अन्येभ्यो दृश्यते इति सूत्रद्वारा डप् प्रत्ययसिति अयं शब्दः सिद्धः भवति। एवं खलु। तत्र कथयति, मूले कथयति कुशो रामसुते दर्भे योक्त्रे द्वीपे कुशञ्जले इति। कुशः इति पुल्लिङ्गे यः वर्तते शब्दः सः रामसुतार्थे भवति, दर्भार्थे भवति, योक्त्रार्थे प्रायः रज्ज्वर्थे, द्वीपार्थे च भवति। कुशञ्जले जलार्थे कुशशब्दः नपुंसकलिङ्गे च भवति इत्युच्यते। ततः कुश इति शब्दानन्तरं पार्श्व आकाश कुश काश एवं भवति खलु। परन्तु ततः पूर्वम् अन्योपि विचारः उच्यमानः वर्तते। इति विश्वः इत्युक्त्वा ततः कथयति शलाकावाची तु स्त्रियां। शलाकावाची यः शब्दः कुशशब्दः वर्तते स तु स्त्रीलिङ्गे भवति इति। तथा च जानपदिति सूत्रेण अयोविकारे ङीषि कुशी इति। जानपदकुण्डकोणस्थलभाजना इत्यादि सूत्रं पठितं खलु। अतः अयोविकारार्थे कुशी इति स्त्रीलिङ्गे भवति। दारुणि तु टाप्, तत्र चेत् टाप् प्रत्ययः भवति कुशा इति भवति। सम्यक्। कुशा वानस्पत्याः स्थतामापातेति श्रुतिः, तथा श्रुतौ अपि श्रूयते इति भावः। अतः कृकमे इति सूत्रे कुशाकर्णीष्विनिति प्रयोगश्च। व्याससूत्रे च हानौ तूपायन शब्दे शेषत्वात् कुशाच्छन्दः इति। तत्र शारीरकभाष्ये अपि एवञ्च श्रुतिसूत्रभाष्याणाम् एकवाक्यत्वे स्थिते आच्छन्द इत्यत्र आङ् प्रश्लेषादिपरः भामतिग्रन्थः प्रौढादिवादमात्रः इति विभावनीयं बहुश्रुतैः। अत्र कः विचारः अस्ति व्याख्यातारमपि पश्यामः। शलाकावाची इति सा च शलाका काष्ठादिनिर्मिता तत्र मानमाः तथा चेति इति पुंसकाधिकारः इति उक्तवान्। अस्तु सर्वो विचारः क्रियते। आदौ तु पश्यन्तु, अतः कृकमे सूत्रे इति कुशाकर्णीषु इति प्रयोगः दर्शितः। नाम कुशशब्दस्य पुंस्त्वं नाम स्त्रीत्वमपि चर्च्यमानं वर्तते। यद्यपि वयमत्र पुल्लिङ्गे नपुंसकाधिकारं पठन्तः स्मः, परन्तु पुल्लिङ्गे अपि अयं शब्दः वर्तते, नपुंसकलिङ्गे अपि अयं शब्दः वर्तते इति खलु विचार्यते इत्यस्ति। परन्तु अयं शब्दः स्त्रीलिङ्गे अपि भवति। दारुणि तु टाप्, कुशावानस्पत्याः स्थ इति इत्यादि श्रुतिः अपि दर्शिता। अतः कृकम् इति सूत्रे प्रदर्शितः प्रयोगः। व्याससूत्रे अपि हानौ तु पायनशब्दे शेषत्वात् कुशाच्छन्दः इति तत्रापि स्त्रीलिङ्गे प्रयोगः कृतः। तदनन्तरं कथयति एवञ्च श्रुतिसूत्रभाष्याणाम् एकवाक्यत्वे स्थितः आच्छन्दः इत्याङ् प्रश्लेषादिपरः भामतिग्रन्थः प्रौढिवादमात्रः इति विभावनीयं बहुश्रुतैः। अर्थात् नाम सः भामतिग्रन्थे तत्र आच्छन्द इति आङ् प्रश्लेषादिपरः वर्तते। नाम कुश आच्छन्द इत्यत्र सवर्णदीर्घः वर्तते इति तत्र भामतिकारः कथयति। परन्तु तथा नास्ति। अत्र कुशा इति शब्दः स्त्रीलिङ्गे अस्ति, तस्मात् छन्दः इति परतः वर्तते। अतः कुशाच्छन्द इति
पृथक् पदमपि तत्र प्रसङ्गवशात् ज्ञेयम् अथवा तत्र समासोऽपि भवितुमर्हति, परन्तु कुशः इति तत्र स्त्रीलिङ्गे एव आवन्तः विषयः वर्तते। अतः तेन यत्र आङ् उपसर्गः तत्र कल्पितः वर्तते सः तु प्रौढिवादमात्रः वर्तते। नाम सम्यक्तया विचिन्त्य न कथितं वर्तते मया एतावन्ति प्रमाणानि यत्र प्रदत्तानि वर्तन्ते कुशशब्दस्य स्त्रियाम्, अतः कुशशब्दः स्त्रीलिङ्गे अपि ग्राह्यः इति ग्रन्थकर्तुः अभिप्रायः भवति इति भावः। सम्यक्। ततः आम्, अस्य प्रकरणस्य नाम पुंनपुंसकाधिकारप्रकरणस्य अन्तिमं सूत्रम् अधुना पठामः। मूले सूत्रं दृश्यते पदाम्बुद ककुदाश्च के शब्दाः अत्र भवन्ति इति चेत् गृह मेह देह पट्ट पटः अष्टापद अम्बुद ककुद एते 8 शब्दाः वर्तन्ते। सम्यक्। अतः एते सर्वेपि शब्दाः तत्र पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति इति भावः। तत्र ग्रह उपादान इति धातोः गेः कः इत्यनेन कप् प्रत्यये सति सम्प्रसारणादिकं कृत्वा गृहशब्दः सिद्धः भवति। मिह सेचन इति धातोः पचाद्यचि सति मेह शब्दः सिद्धः भवति। दिह उपचये इति धातोः अकर्तृजकारकसंज्ञायाम् इत्यनेन घः प्रत्यये सति मेह शब्दः सिद्धः भवति। पटकतौ इति धातोः तप् प्रत्यये सति ष्टुत्वादिकं कृत्वा पट्ट इति शब्दः सिद्धः भवति। पट इति अयं पटः शब्दः अस्ति अग्रे। पटेन हन्यते इति पठ इति उपपदे हनहिंसागत्योः इति धातोः हन्येभ्यो दृश्यन्ते इति डप् प्रत्यये सति पटः इति शब्दः सिद्धः भवति। पट इति शब्दः सिद्धः भवति। तदनन्तरं पटं जहाति इति विग्रहे ओहाक्त्यागे पट उपपदे ओहाक्त्यागे तत्र नाम एकप्रकारः अत्र उक्तः व्युत्पत्तेः। अपरः प्रकारः एषः पटं जहाति इति पट उपपदे ओहाक्त्यागे इति धातोः आतोनुपसर्गे कः इति कप्रत्यये सत्यपि पटः शब्दः साधयितुं शक्यते इति प्रकारद्वयम् अत्र चिन्तयितुं शक्यते। तदनन्तरम् अष्टापद इति शब्दः वर्तते, एवं खलु। तत्र 8 धातवः नाम पदानि 8 पदानि अस्य इति विग्रहे 8 धातवः पदानि स्थानानि अस्य इति विग्रहे सति पद इत्यनयोः समासः भवति। अष्टनः संज्ञायाम् इत्यनेन पूर्वपदस्य दीर्घः भवति। अष्टापद इति सिद्धः भवति शब्दः। तथा अम्बुद अम्बु ददाति इति विग्रहे अम्बुपदे दा धातोः कप् प्रत्यये सति अम्बुद शब्दः सिद्धः भवति। ततः ककुद इति वर्तते। कं सुखं कौति इति क उपपदे सति कुशब्दे इति धातोः क्विप् च इति कुप् प्रत्यये सति ककुद् इति शब्दः सिद्धः भवति। अतः एते सर्वेपि शब्दाः पुल्लिङ्गे अपि भवन्ति नपुंसकलिङ्गे अपि भवन्ति इति भावः। इति पुंनपुंसकाधिकारः अत्र सम्पन्नः भवति। इदानीं वयं तत्र अविशिष्टलिङ्गाधिकारं पठामः। नाम अस्मिन् अधिकारे तादृशाः शब्दाः वर्तन्ते येषां विशेषेण किमपि लिङ्गं न भवति। पुल्लिङ्गं वा नपुंसकलिङ्गं वा अथवा स्त्रीलिङ्गम् एव भवति इति नास्ति। सर्वस्मिन्नपि लिङ्गे तेषां व्यवहारः भवितुम् अर्हति। सर्वस्मिन् लिङ्गे विद्यमानाय पदार्थाय तेषां व्यवहारः भवितुम् अर्हति। अतः अत्र प्रथमम् अधिकारसूत्रमुच्यते अविशिष्टलिङ्गं। तत्र व्याख्याता कथयति तत्तद्लिङ्गवाचकता प्रयुक्तकार्यविशेषशून्यम्, एवं खलु। नाम अत्र तत्तद्लिङ्गवाचकता कार्यविशेषः प्रकृते न भवति इति भावः। नाम विशेषेण अत्र किमपि लिङ्गं न भवति शब्दानां, सर्वस्मिन् अपि लिङ्गे समानत्वमेव भवति इति। तत्र आम्, प्रथमं सूत्रं पठामः। प्रथमं सूत्रमादाय व्याख्याता किमपि न कथयन्नस्ति। सूत्रं वर्तते नाम प्रथमात् अनन्तरम् अधिकारसूत्रानन्तरम् अव्ययं कतियुष्मदः, एवं खलु। तत्र अव्ययमिति प्रथमाविभक्तेः एकवचनान्तं भवति। कतिश्च युष्मच्च अस्मच्च। अव्ययं कति युष्मदस्मदः, एवं तत्र किञ्चित् लेखने भेदः जातः अस्ति। मम पुस्तके सूत्रे लेखने दोषः जातः अस्ति, अतः तत् सम्यक् कुर्वन्तु कृपया। अव्ययं कति युष्मदस्मदः कोऽर्थः स्पष्टत्वान् मूलेनोक्तं। नाम अव्ययसंज्ञकाः ये शब्दाः वर्तन्ते, कति इति शब्दः यः वर्तते, युष्मदि यः शब्दः वर्तते, अस्मदि यः शब्दः वर्तते, सम्यक् ते अविशिष्टलिङ्गाः भवन्ति। नाम त्रिषु अपि लिङ्गेषु समानरूपेण भवन्ति इति भावः। अव्ययानि अस्माभिः पठितानि स्वरादिपातमव्ययं तद्धितश्चासुरविभक्तिकृन्वयजन्तः क्त्वातोऽसुनः अव्ययीभावश्च, एवं खलु। एभिः सूत्रैः येषाम् अव्ययसंज्ञा भवन्ति ते शब्दाः।
अपि च युष्मच्छब्दः पठितः, अस्मच्छब्दः पठितः, तत्र त्वं युवां यूयं कति शब्दः पठितः, कति बालिकाः, कति पुरुषाः, कति देवाः, सर्वमपि कति पत्राणि समानतया भवति, एवं खलु। युष्मद् त्वं युवां यूवम् इति सर्वेभ्यः समानरूपेण प्रयुज्यते। अस्मद् अहम् आवां वयम् इति समानरूपेण प्रयुज्यते। अतः अत्र विशेषेण लिङ्गं तत्र नाम सर्वस्मिन् अपि लिङ्गे एतेषां समानता भवति। अविशिष्टलिङ्गं नाम लिङ्गकोटौ एव न तिष्ठन्ति, एतेषां किमपि लिङ्गमेव न भवति इति वस्तुतः वक्तव्यं। सम्यक्। ततः अग्रे सूत्रमुच्यते ष्णान्ता संख्या ष च ण च ष्णौ ष्णौ अन्ते यस्याः सा ष्णान्ता संख्याति प्रथमान्तं च पदं भवति। तत्र उच्यते ष्णान्ता या संख्या वर्तते सा संख्या अविशिष्टलिङ्गा भवति, शिष्टा पर्वत् इति उच्यते। शिष्टा पर्वत् इत्यस्य व्याख्यानं पश्चात् करिष्यामः। ष्णान्ता शान्ता संख्या का अस्ति षष्, यथा षट् इति सिद्ध्यति खलु। नान्ता का अस्ति पञ्चन, सप्तन, अष्टन, नवन, दशन इति नित्यबहुवचनान्ताः सर्वासु च विभक्तिषु रूपाणि भवन्ति, परन्तु नित्यबहुवचनान्तमेव। सम्यक्। अतः शान्ताः आसां संख्यानां विशिष्टलिङ्गं न भवति, त्रिषु अपि लिङ्गेषु समानता भवति। शिष्टा पर्वत् इत्युच्यते, एवं खलु। नाम अवशिष्टा या संख्या का अवशिष्टा, एक, द्वि, त्रि, चतुर्। सम्यक्। तत्र उदाहरणानि दत्तानि खलु। एकः पुरुषः, एका स्त्री, एकं कुलं, पर्वत कोऽर्थः नाम शेषसंख्या अवशिष्टा या संख्या वर्तते तस्य परशब्दवत् लिङ्गं भवति। पर्वत नाम विशेष्यशब्दानुसारं लिङ्गं भवति। यथा एकः पुरुषः, एका स्त्री, एकं कुलम् इति मूले उक्तमेव खलु। अत्र व्याख्याता किं कथयति, पूर्वोक्तशब्दान्यतमत्वावच्छिन्नप्रतियोगिताकभेदवन्तः संख्या शब्दाः इति भावः। नाम षणान्ता इत्यत्र पूर्वं याः परिगणिताः षकारान्ताः नान्ताः च ताभ्यः अवशिष्टाः संख्याः किमपि नास्ति, न्यायशैल्या वदन् अस्ति तावदेव। पर्वत विशेष्यवदित्यर्थः तावदेव इत्येव अत्र विशेषः वर्तते। अग्रिमं सूत्रं पठामः। सूत्रं भवति गुणवचनञ्च। तत्र गुणं वक्ति इति गुणवचनं प्रथमाविभक्तेः एकवचनान्तं भवति। अविशिष्टलिङ्गम् इति अत्र प्रकृते अनुवर्तते। समीचीनं। तर्हि गुणवाचकः यः शब्दः वर्तते सः अपि अविशिष्टलिङ्गतां भजते, नाम विशेष्यानुसारं भवति इति अर्थः अत्र अवगन्तव्यः। सम्यक्। उदाहरणं दीयते। व्याख्याता कथयति पर्वदित्यनुवर्तते, नाम पर्वत् इत्यस्य अनुवर्तनं भवति। तर्हि लिङ्गानुशासनस्य एव इदं वाक्यं भवति, परन्तु सूत्रत्वेन तु न परिगणितं वर्तते। किं शिष्टा पर्वत, तर्हि पर्वत् इत्यनुवर्तते नाम विशेष्यवद् भवति इति भावः इति अत्र अवगन्तव्यं। समीचीनं। तर्हि शुक्लः पटः, शुक्ला पटी, शुक्लं वस्त्रं। तर्हि पटः इति विशेष्यपदं पुल्लिङ्गे अस्ति, अतः शुक्लः इत्यपि पुल्लिङ्गे एव भवति। पटी इति स्त्रीलिङ्गे वर्तते इति कृत्वा शुक्ला इत्यपि अदन्तलक्षणेटापि अस्ति, स्त्रीलिङ्गे एव भवति। वस्त्रम् इति नपुंसकलिङ्गे अस्ति इति कृत्वा शुक्लम् इत्यपि नपुंसकलिङ्गे एव भवति इति भावः। सम्यक्। ततः अग्रिमं सूत्रम् अत्र भवति कृत्याश्च। कृत्यप्रत्ययान्तः पर्वतबोध्याः इति उच्यते। कृत्याः इति प्रथमविभक्ते बहुजनान्तं भवति, च इति च अव्ययपदं भवति। सम्यक्। कृत्यप्रत्ययाः तव्यतव्यानीयरादयः अस्माभिः सुष्ठु पठिताः वयं जानीमः। अतः तत्रापि यथा विशेष्यं भवति तथा, यथा ग्रामः द्रष्टव्यः, नगरं द्रष्टव्यं, कथा अथवा तत्र नगरी द्रष्टव्या, पूः द्रष्टव्या, एवं रीत्या अत्रापि पर्वतनां विशेष्यवत् लिङ्गं भवति इति भावः। सम्यक्। अग्रिमं सूत्रं भवति करणाधिकरणयोर्ल्युट् च। सम्यक्। करणार्थे अधिकरणार्थे च विहितः यः ल्युट् सः अपि अविशिष्टलिङ्गः भवति, अविशिष्टलिङ्गी वा भवति इति भावः। तस्य उदाहरणं न दत्तं, परन्तु अस्माभिः करणे ल्युट् अधिकरणे च ल्युट् असकृतपूर्वं पठितः वर्तते एव। यथा तत्र करणाधिकरणयोश्च इत्यत्र इद्मप्रव्रश्चनः ल्युट् प्रत्ययान्तः शब्दः। कुठारः, तत्र कुठारः इति विशेष्यपदभूतः भवति। इद्मप्रव्रश्चनः इति तस्य ल्युडन्तस्यापि तत्र विशेष्यलिङ्गता नाम पर्वत् नाम विशेष्य, परशब्देन अत्र विशेष्यं गृह्यते, विशेष्यलिङ्गता एव भवति। ततः अधिकरणे गोदोहनी स्थाली नाम गोदोहनं क्रियते अस्याम् इति, तत्र स्थाली इति स्त्रीलिङ्गे भवति, अतः स्त्रीलिङ्गता एव तत्रापि भवति इति। उदाहरणानि सर्वाणि पूर्वं पठितानि सन्ति इति कृत्वा विशेषेण अत्र नोक्तम्। अग्रिमं सूत्रम्, अन्तिमं च सूत्रमत्र पठामः। सर्वादीनि सर्वनामानि स्पष्टार्थेयं त्रिसूत्री इत्येव अस्ति, सूची इति दृश्यते, तत् परिष्करणीयम्।
कथयति सर्वादीनि सर्वनामानि व्याख्याता कथयति सर्वादीनि सर्वनामानि सर्वनामसंज्ञकानि सर्वादीनि परवद्बोध्यानि नाम तद् विशेष्यवद् बोद्धव्यानि इति भावः स्पष्टार्थेति उक्तं खलु स्पष्टार्थेति त्रिसूत्री कथयति व्याख्याता लोकव्युत्पत्त्यैव तत्तत् लिङ्गाभिधानसिद्धत्वात् अतएव लिङ्गमशिष्यं लोकाश्रयत्वाल्लिङ्गस्य इति भगवता भाष्यकृतोक्तं तेन यौगिकेषु शब्देषु लोकव्युत्पत्तिरेव लिङ्गाभिधाने प्रमाणम् इति सिद्धं नाम लोकादेव अत्र लिङ्गनिर्णयः कर्तुं शक्यते तथापि स्पष्टार्थम् अत्र एषा त्रिसूत्री उक्ता वर्तते त्रयाणां सूत्राणां समाहारः त्रिसूत्री सम्यक् इति अवशिष्टलिङ्गप्रकरणमपि अत्र सम्पन्नं भवति इति लिङ्गानुशासनं समाप्तम् इति मूले उक्तम् इति लिङ्गानुशासनविवरणमिति व्याख्याता कथयति ततः कथयति इति श्रीमदनन्तकल्याणसद्गुणनिधानाखिलपण्डितसार्वभौमभूमण्डलसञ्चारि विमलतरानवद्य सद्यशः पार्वणपीयूषभान् पीयूषभान्वगस्त्यकुलवंशावतंस श्रीमद्भगवदेव मिश्रात्मजभैरवमिश्रप्रणीतं लिङ्गानुशासनव्याख्यानं सम्पूर्णाचेयं सिद्धान्तकौमुदी इति उच्यते परन्तु वयं सद्यः सिद्धान्तकौमुदीं उपसंहरन्तः न स्मः अस्माभिः पाणिनीयशिक्षा अपि पठनीया वर्तते ततः परमेव वयं सिद्धान्तकौमुद्याः उपसंहरणं करिष्यामः परन्तु महदिदं प्रकरणं लिङ्गानुशासनाख्यम् अत्र प्रवृत्तं लिङ्गानुशासनाख्यस्य दशमः अन्तिमश्च एष पाठः अत्र सम्पन्नः अग्रिमं प्रकरणं पाणिनीयशिक्षाख्यं प्रकरणम् अथवा पाणिनीयशिक्षा इति श्लोकात्मकं ग्रन्थञ्च आदाय वयम् उपस्थिताः भविष्यामः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरिदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् नमो नमः।